जगद्धात्री नमस्तुभ्यम् विष्णोश्च प्रियवल्लभे यतो ब्रह्मादयो देवा सृष्टिस्थित्यन्धकारिणः नमस्तुलसी कल्याणी नमो विष्णुप्रिये शुभे नमो मोक्षप्रदे देवी नमः सम्पत्प्रदायिके तुलसी पातु माम् नित्यम् सर्वाभत्योऽपि सर्वदा कीर्तितापि स्मृता वापि पवित्रयति मानवम् नमामि शिरसा देवीम् तुलसीम् विलसत्तनुम् याम् दृष्ट्वा पापिनो मर्त्य मुच्यन्ते सर्वकिल्पिषात् तुलस्या रक्षितम् सर्वम् दुजक्येतच्चराचरम् या विनिर्हन्ति पापानि दृष्ट्वा पापिभिर्नरैः नमस्तुलस्यतितराम् यस्यै दत्ता बलिः खलौ कलयन्ति सुखम् सर्वम् स्त्रियो वश्यास्तथा परे तुलस्यानापरम् किञ्चित् दैवतम् जगतीतले यया पवित्रितो लोको विष्णुसङ्गेन वैष्णवः तुलस्याः पल्लवम् विष्णु शिरस्यारोपितम् कलौ आरोपयति सर्वाणि श्रेयांसि वरमस्तके तुलस्याम् सकला देव वसन्ति सततम् यतः अधस्तयार्चये लोके सर्वान् देवान् समर्चयन् नमस्तुलसि सर्वज्ञे पुरुषोत्तमवल्लभे पाहि माम् सर्वपापेभ्यः सर्वसम्पत्प्रदायिके इति स्तोत्रम् पुरा गीतम् पुण्डरीकेण धीमता विष्णुमर्चयताम् नित्यम् शोभनैस्तुलसीदलैः तुलसी श्रीमहालक्ष्मी विद्या विद्या यशस्विनी धर्मा धर्मानना देवी देवदेव मनःप्रिया लक्ष्मीः प्रियसखी देवी द्यौर्भूमिरचलाचला षोडशैतानि नामानि तुलस्याः कीर्तयेन्नरः लभते सुधराम् भक्तिम् अन्ते विष्णुपदम् भवेत् तुलसी श्रीभूर्महालक्ष्मीर्पद्मिनी श्रीहरिप्रिया तुलसी श्रीशकिशुभे पापहारिणि पुण्यते नमस्ते नारदनुते नारायण मनःप्रिये What is this name?